नमस्ते प्रिय प्रेक्षकः। अत्र कल्याणवर्मणः सारावल्याः 18तम अध्यायात् स्वीकृतः अन्तिमः श्लोकः अहमत्र पठामि। भवन्तः श्लोकमिमं पठन्तु। सुमनस्कः स्वन्मादो राज्ञामतिवल्लभो विगतशोकः निद्रादुरो दरिद्रः कुजबुधगुरुशुक्र रविपुत्रैः। अतः श्लोकस्य सारांशस्य वयं चर्चां कुर्मः। श्लोकेऽस्मिन् जातः अत्र पञ्चग्रह योगे जातः नरः कीदृशः भवति इति कल्याणवर्मा विशदीकरोति। अत्र योगेऽस्मिन् त्रयः शुभग्रहाः द्वौ पापग्रहौ च आगताः भवन्ति। अत्र शुभग्रहेषु बुधः गुरुः शुक्रः च, पापग्रहयोः कुजः रविपुत्रः सूर्यश्च आगतौ भवतः। अत्र योगेऽस्मिन् जातः नरः सुमनस्कः भवति। शोभनः मनः यस्य सः सुमनस्कः, सः शोभनमनोयुक्तः भवति इत्यर्थः। अस्य मनः शोभनः एव भवति। पुनः सः सोन्मादः भवति, सः उन्मादयुक्तः भवति इत्यर्थः। उन्मादेन सह वर्तते इति सोन्मादी, सः उन्मादयुक्तः नरः भवति इत्यर्थः। पुनः सः विगतशोकः भवति। विगतं शोकं यस्य सः विगतशोकः, सः अशोकः भवति इत्यर्थः। पुनः सः राज्ञाम् अतिवल्लभः भवति, सः राजगणानाम् अत्यन्तं वल्लभः भवति। स्वस्य सामर्थ्येन राजगणाः तम् अङ्गीकुर्वन्ति इत्यर्थः। पुनः सः निद्रादुरः भवति, सः निद्रया आदुरः भवति, सः निद्रालुः भवति इत्यर्थः। पुनः सः दरिद्रः भवति, सः सम्पन्नः न भवति, दारिद्र्येण एव सः स्वजीवितं नयति इत्यर्थः। धन्यवादः।